सर्वेषां यात्रिकाणाम् आकाशयानोड्डयने स्वागतम्। अस्माकम् उद्देश्यं वः सुरक्षितं तथा सुखकारी यात्रा प्रदानम् अस्ति। वः सर्वान् गन्तव्यस्थानं समये प्रापयेम इत्येव अस्माकं प्राधान्यता। कृपया सर्वेपि आसनपट्टिं बध्नन्तु। यदा आसनपट्टिसङ्केतं प्रचलिष्यति तदा आसने एव उपविश्यताम्। देव्यः तथा सज्जनाः समस्तकार्यगणतः प्रार्थनास्ति यदापत्कालीनसमीक्षणे ध्यानं यच्छन्तु। अस्मिन् विमाने 6 आपत्कालीननिर्गमाः सन्ति। समीपस्थं निर्गमं जानन्तु तथा लक्ष्ये स्थापयन्तु। यदि प्रबलता नश्यति तर्हि शान्तिं रक्षित्वा कार्यगणस्य च सूचनान् पालयन्तु। आम्लजनकच्छादनं स्थाने एव उपरितः लोप्यते। मुखाच्छादनं धृत्वा पट्टिकाम् आकर्षतु। असम्भाव्यसन्दर्भेषु आसनस्य अधस्थिता जीवपालका उपयोजन्ताम्। कृपया सर्वाणि विद्युत्यन्त्राणि अवरम्भयन्तु। विमानयाने धूम्रपानं निषिद्धमस्ति। इदानीं समयः 2:15। विमानम् अधुना उड्डयनार्थं सिद्धमस्ति। धन्यवादः।